ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षोडशं दशकम्। नरनारायणावतार वर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्च तनयोधमनुस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पितृषु स्वधाञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। मूर्तिभिः धर्मगृहिणीं सुषवे भवन्तम् नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषोर्नुनुवुः सुरौघाः। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपःसमराभिलव्यैः पर्याय निर्मित तपस्समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवासीः शक्रोत ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारम् कामो वसन्तमलया निलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाजा भीत्यालमङ्गजवसन्तसुराङ्गणावः मन्मानसन्तु जुषुध्वमिति ब्रुवाणः त्वौ विस्मयेन परितस्तुवतामथैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरोर्वशीं तां दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोऽन्तः नात्यादृतिस्त्वयि च कष्टमशान्तिरासीत् येनौ विरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् क्रोद्धेशमर्थितमखः स तु कृत्तशीर्षः देवप्रसादितः रादत्तलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतार वर्णनं नाम नरनारायणावतार वर्णनं दक्षयाग वर्णनं चेति षोडशं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ सप्तमं दशकं ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुरनाद्रता सा त्वामेव नित्यमगतिः शरणं गताभूत् अङ्गे पितुः सुरचिपुत्रकमुत्तमन्तं दृष्ट्वा द्रुहः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरच्या दुस्सन्त्यजा खलु भवद्विमुखैरसूया
त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरक्ति निहतः स गतो निजाम्बां सापि स्वकर्मगति सन्तरणाय पुंसां त्वत्पादमेव शरणं शशवे शशंस आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ट नारद निवेदित मन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसात्वित चित्तवृत्तौ भालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान् तावत् तपोबल निरुच्छ्वसिते दिगन्ते देवार्थितस्त्वमुदयत् करुणार्द्रचेताः त्वद्रूपचित्रसनिलीनमतिः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शन प्रमथ भारतरङ्गितं दृग्ध्यान्निमग्नमिव रूपरसायनेति तुष्टूषमानमवगम्य कपोलदेशे संस्पृष्टवानसिदरेण तथा दातरेण तावद्विबोध विमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावं राज्यञ्चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्यूचिषित्त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः क्रेमी चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमाधृतराज्यभारः यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनोज्ञा शान्त्या प्रसन्नहृदयात् धनदादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन्ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वं पातालयाधिपनरुन्धि ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ अष्टादशं दशकं पृथुचरितवर्णनं जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषौ व्यथितमतिः स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौरार्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपति न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सत्यादैः परिणुत भावि भूरिवीर्यः वेनात्या कबलित सम्पदं धरित्रीम् आक्रान्तान् निज धनुषा समापकाशीः भूयस्तान् निज कुल मुख्य वत्सयुक्तैः
देवादैः समुचितचारुभाजनेषु अन्नाधिन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनो मधुतुहस्त्वम् आत्मानैयजति मखैस्त्वयन्नित्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुष्यतमख एत्यनीचवेशः ऋत्वाश्वन्तवतनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं मह्नौतं मुनिवरमण्डले जुभूषौ रुन्धानि कमलभवे क्रतुः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वम् तत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिनिवहं हितानि शंसन् अक्षिष्ठासनखमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीय पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनम् पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हेर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतससुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुस्सृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशोर्मनोहरम् तदा भवतीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवतात्मता ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसां तावदया च तामपि त्वमेव कारुण्यभरात्परानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान् तनयां महीरुहां तया रमध्वन्तशलक्षवत्सरीं सुतोस्तु दक्षो ननु तक्षणाच्च मां प्रयास्यथेत्यन्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान् तनयामवाप्यताम् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते
अथ विंशतितमं दशकम् ऋषभयोगीश्वरचरितवर्णनम् प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेयराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टु अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञ स्वतुल्यं सुतमर्त्यमानः स्वयं जनिष्वेऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूरिषभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववश्च नास्मिन्न जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन व्यदधासु वर्षं जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतन्तनूजाम् येषां क्षितीशो भरतोऽग्रजन्मा नवा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृद्धम् अधा जडोन्मत्तपिशाचचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां मयि महीनात्मरसाभिलीनः क्षयौ रतङ्गो मृगकाकचर्यां चिरञ्चरन्नाप्य परं स्वरूपं तवाहृताङ्घः कुटुकाचले त्वं तापान् ममापाकुरुवाथ नाथ इति श्रीमन्नारायणीय ऋषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ एकविंशतितमं दशकम् जम्बूद्वीपादिषु भगवतुपासना प्रकार वर्णनम् मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रधान वनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानं सङ्कर्षणात्मकमदीश्वर संश्रये त्वाम् भद्राश्वनामक इलावृत पूर्ववर्षे भद्रश्रवोभिऋषिभिः परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीशतनुं भवन्तं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्ध ज्ञानप्रदन्नरहरिं भगवन् भवन्तं वर्षे प्रतीचिललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानं तस्या प्रियाय धृतकामतनुं भजे त्वाम् रम्येह्युदीचि खलु रम्यकनाम्नि वर्षे त्वद्वर्षनाथमनुवर्य सपर्यमानम् भक्तैकवत्सलममत्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तं वर्षं हिरण्मयसमाह्वयमौतराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गम्
संसेवते पितृगणप्रवरो यमायं त्वं त्वां भजामि भगवन् परिचिन्मयात्मन् किञ्चोत्तरेषु पुरुषप्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राघघृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् प्लाक्षेकरूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामणिवह्निरूपं क्रौञ्चेम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वै ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धि नरकं मम सिन्धुशायन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवतुपासना प्रकार वर्णनं नाम एकविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन् नमस्ते, नारायणाखिलगुरो भगवन् नमस्ते। अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमे गुरोर्गिरा काननमीत्य दृष्टवान् सुधृष्टशीलां कुलटां मदाकुलां स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः तदौ भवन्नामयुते सुते रतिं समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भिया पुरा मनाक्त्वत्स्मृतिवासना बलात् जुहाव नारायण नामकं सुतं दुराशयस्यापि तदात्मनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजा पीठपटा मनोरमाः अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चते त्यारुरुधुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृते विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यो विहिता व्रतादयः पुनन्ति पापन्न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति त्वयिम् इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे प्रणाम बुद्ध्यापि मुकुन्द कीर्तनं दहत्य घौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे
इतीरितैर्याम्य भटैरपाश्रिते भवद्भटानां च गणीतिरोहिते भवस्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसो येषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन् परो हि दक्षः त्वत्सेवनौ विदितसर्गविवृद्धिकामः आविर्बभूवित तदा लसदष्टबाहुः तस्मै वरं ददिथतां च वधूमसिग्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्पृशिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् कौहित्रसूनुरत तस्य स विश्वरूपः त्वत्सूत्रवर्मितमजाप्यदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वचैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुह्यत वशस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राश्य सम्प्राप्य तावदुपदश्य सुतस्य जीवम् सम्प्राप्य तावदुपदश्य सुतस्य जीवम् तस्यास्मि पुत्रेति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चन विधौ नृपतिन्यनुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः तत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरथ सोऽपि च लक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् संगापयन् गुणगणं तव सुन्दरीभिः संगातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गचारीं तं शङ्करं परिहसन्नु मयाभिषेपे निस्सम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधि भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव मां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते।